Chapter 13, Shloka 12. नेयं यत्तत् प्रवक्ष्यामि नेयं यत्तत् प्रवक्ष्यामि नेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते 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 नेयं यत्तत् प्रवक्ष्यामि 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 यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म अनादिमत्परं ब्रह्म अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते न सत्तन्नासदुच्यते न सत्तन्नासदुच्यते अनादिमत्परं ब्रह्म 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 न सत्तन्नासदुच्यते नेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.